ದೇವಿ ವೈಭವ ಆಶ್ಚರ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರ ಶ್ರೀದೇವಿಯ ನೂರ ಎಂಟು ಹೆಸರುಗಳನ್ನು ಒಳಗೊಂಡಿರುವ ಸ್ತೋತ್ರವಾಗಿದೆ ಈ ಸ್ತೋತ್ರದಲ್ಲಿ ಭಕ್ತರು ದೇವಿಯ ಮಹಿಮೆ ಮತ್ತು ವೈಭವವನ್ನು ಕೊಂಡಾಡುತ್ತಾರೆ ಈ ಸ್ತೋತ್ರದಲ್ಲಿ ಪ್ರತಿಯೊಂದು ಹೆಸರನ್ನು ಪಠಿಸುವುದರಿಂದ ಭಕ್ತರು ದೇವಿಯ ಆಶೀರ್ವಾದ ಮತ್ತು ಅನುಗ್ರಹವನ್ನು ಪಡೆಯುತ್ತಾರೆ ಎಂದು ನಂಬಲಾಗಿದೆ ಈ ಸ್ತೋತ್ರವನ್ನು ಪಠಿಸುವುದರಿಂದ ಆಗುವ ಪ್ರಯೋಜನಗಳು ದೇವತೆಯ ಅನುಗ್ರಹವು ನಿಮಗೆ ಸಿಗುತ್ತದೆ ನೀವು ಭಕ್ತಿ ಮತ್ತು ಮುಕ್ತಿಯನ್ನು ಪಡೆಯುತ್ತೀರಿ ಸಂಪತ್ತು ಆರೋಗ್ಯ ಮತ್ತು ಅದೃಷ್ಟವನ್ನು ಪಡೆಯುತ್ತೀರಿ ಜ್ಞಾನ ಮತ್ತು ಶಕ್ತಿಯನ್ನು ಪಡೆಯುತ್ತೀರಿ ಕುಟುಂಬದಲ್ಲಿ ಸಂತೋಷ ಮತ್ತು ಶಾಂತಿಯನ್ನು ಪಡೆಯುತ್ತೀರಿ देवी वैभव आश्चर्य अष्टोत्तर शतनाम स्तोत्रम् अस्य अष्टोत्तर शत स्तोत्र महामन्त्रस्य श्रीदेवीवैभवाश्चर्य ऋषिः आनन्दभैरवऋषिः अनुष्ठुप्छन्दः श्री आनन्दभैरवी आनन्द देवता आम् बीजम् ह्रीं शक्तिः श्रीं कीलकम् मम श्री आनन्दभैरवी श्रीमहात्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् कुङ्कुमपङ्कसमाभामङ्कुशपाशेक्षुकोदण्डशराम् पङ्कजमध्यनिषण्णाम् पङ्केरुहलोचनां परां वन्दे पञ्चपूजा लं पृथिवीव्यात्मिकायै गन्धं समर्पयामि हम् आकाशात्मिकायै पुष्पै पूजयामि यं वायुवात्मिकायै धूपमाघ्रापयामि रम् आज्ञात्मिकायै दीपं दर्शयामि वम् अमृतात्मिकायै अमृतं महा नैवेद्यम् निवेदयामि सं सर्वात्मिकायै सर्वोपचारान् समर्पयामि ॐ ऐं ह्रीं श्रीं परमानन्दलहरीपरचैतन्यदीपिका स्वयम् प्रकाशकिरणानित्यवैभवशालिनी विशुद्धकेवलाखण्डसत्यकालात्मरूपिणी आदिमध्यान्तरहिता महामायाविलासिनी गुणत्रय परिच्छेत्री सर्वतत्त्वप्रकाशिनी स्त्रीपुंसभावरसिका जगत्सर्गादिलम्पटा अशेषनामरूपादिभेदच्छेदरविप्रभा अनादिवासनारूपा वासनोद्यत्प्रपञ्चिका प्रपञ्चोपशमप्रौढा चराचर जगन्मयी समस्तजगदाधारा सर्वसञ्जीवनोत्सुका भक्तचेतोमयानन्तस्वार्थवैभवविभ्रमा सर्वाकर्षणवश्यादि सर्वकर्मधुरन्धरा विज्ञानपरमानन्दविद्या आयुरारोग्यसौभाग्या बलश्री कीर्तिभाग्यदा धनधान्यमणि वस्त्रभूषणलेपनमाल्यदा गृहग्राममहाराज्य साम्राज्य सुखदायिनी सप्ताङ्गशक्तिसम्पूर्णा सार्वभौमफलप्रदा ब्रह्मविष्णुशिवेन्द्रादि पदवीश्राणनक्षमा भुक्तिमुक्तिमहाभक्तिवीरक्त्वैद्वतदायिनी निग्रहानुग्रहाध्यक्षा ज्ञाननिद्वैर्तदायिनी परकायप्रवेशादि योगसिद्धिप्रदायिनी शिष्टसञ्जीवनप्रौढा दुष्टसंहारसिद्धिदा लीलाविनिर्मितानेककोटिब्रह्माण्डमण्डला एकानेकात्मिका नानारूपिण्यर्थाङ्गनेश्वरी शिवशक्तिमयी नित्यशृङ्गारैकरसप्रिया तुष्टापुष्टापरिच्छिन्ना नित्ययौवनमोहिनी समस्तदेवतारूपा सर्वदेवादिदेवता देवर्षिपितृसिद्धादि योगिनी भैरवात्मिका निधि सिद्धिमणि मुद्रा शस्त्रास्त्रायुधभासुरा छत्रचामरवादित्रपता काव्यजनाञ्चिता हस्त्यश्वरथपादाताम् मात्या सेनानुसेविता पुरोहितकुलाचार्य गुरुशिष्यादिसेविता सुधासमुद्रमद्योद्यत् सुरद्रुमनिवासिनी चिन्तामणिगृहान्तस्ता मणिमण्टपमद्यगा रत्नसिंहासनप्रोद्यच्छिवमञ्चाधिशायिनी सदा शिवमहालिङ्गा मूलसङ्घट्टयोनिका योनिका, लिङ्गसङ्घर्षा कण्डू सङ्क्षुब्धमानसा कलोऽद्यद्बिन्दुकाळिन्यातुर्यनादपरम्परा नादान्तानन्दसन्दोहस्वयम् व्यक्तवचोऽमृता कामराजमहातन्त्ररहस्याचारदक्षिणा रहस्याचार दक्षिणा मकारपञ्चकोद्भूता प्रौढान्तोल्लस सुन्दरी श्रीचक्रराजनिलया श्रीविद्यामन्त्रविग्रहा अखण्डसचिदानन्द शिवशक्त्यैक्यरूपिणी त्रिपुरा त्रिपुरेशानी महात्रिपुरसुन्दरी त्रिपुरावासरसिका त्रिपुराश्रीश्वरूपिणी महापद्मवसान्तस्ता श्रीमत्त्रिपुरमालित्रिपुरसिद्धाम्बा श्रीमहात्रिपुराम्बिका महा नवचक्रक्रमादेवी महात्रिपुरभैरवी श्रीमाता ललिताबाला राजराजेश्वरी शिवा उत्पत्तिस्थितिसंहारक्रमचक्रनिवासिनी अर्थमेर्वात्मचक्रस्ता सर्वलोकमहेश्वरी वल्मीकपुरमध्यस्ता जम्बूवननिवासिनी अरुणाचलशृङ्गस्ता व्याघ्रालयनिवासिनी श्रीकालहस्तिनिलया काशीपुरनिवासिनी श्रीमत्कैलासनिलया द्वादशान्तमहेश्वरी श्रीषोडशान्तमध्यस्था सर्ववेदान्तलक्षिता श्रुतिस्मृतिपुराणेतिहासागमकलेश्वरी भूतभौतिकतन्मात्रा देवता प्राणहृण्मयी जीवेश्वरब्रह्मरूपा श्रीगुणाढ्या गुणात्मिका अवस्थात्रयनिर्मुक्ता वाग्रमो मामहीमयी गायत्री भुवनेशानी दुर्गाकाळ्यादिरूपिणि मत्स्यकूर्महादिनारूपविलासिनी महायोगीश्वराराध्या महावीरवरप्रदा सिद्धेश्वरकुलाराध्या श्रीमच्छरणवैभव पुनद्ध्यानम् कुङ्कुमपङ्कसमाभामङ्कुशपाशेक्षु कोदण्डशराम् पङ्कजमध्यनिषण्णाम् पङ्केरुहलोचनाम् परां वन्दे इति श्रीगर्पकुलार्णवतन्त्रे देवी वैभवाश्चर्याष्टोत्तर शतनामस्तोत्रम्